बस यहीं से मिल जाएगा। कालिका घोर रूपाद्या सर्वकाम फलप्रदा सर्वदेव स्तुता देवी शत्रुनाशं करोति ओम ह्रीं स्वरूपिणीं च ह्रां ह्रीं ह्रां रूपिणीं तथा ह्रां ह्रीं ह्रां ह्रं स्वरूपा च सदा शत्रुनुपलक्षति ओम ऐं ह्रीं रूपिणी देवी भवबन्धन विमोचने ह्रीं सकलां ह्रीं निपुंसां सर्वदामं या संभवतो दैत्योनुसुम्भश्च महासुरा वैरिनाशाय वन्देतां कालिकां शङ्करप्रियां ब्रह्मीशो वैष्णवी च वाराही नारसिंहा कौमार्देन्द्री चामुण्डा खादन्तु सुरेश्वरी घोरूपा चण्डमुण्डविनाशिनी मुण्डमाला धृताङ्गी सर्वदा पातु मां सदा श्रीकालिका दिव्यै नमः। श्रीवर्चस्यमायुष्यमारोग्यं मा विधाक्षोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं षट्संवत्सरं दीर्घमायुः। बोलिए श्री महाकाली माता की। आसन दें, आसन दे, बैठेंगे क्या? बैठो तो आसन ले लीजिए, अगर ऐसे ही लो। हम हाँ हाँ बिल्कुल, वो हमने जूम किया था, बात कर रहे थे ना आप लोग। जय माई की जय हो। श्री ललिता महात्रिपुर सुंदरी की। मैं पंडित धीरज मिश्रा, नैमिषारण्य, कालीपीठ, राजराजेश्वरी, जगत अधिष्ठात्री महाभगवती ललिता अम्बा महायज्ञ का नवरात्रि के उपलक्ष्य में एवं काम कामेश्वरी माँ भगवती का यज्ञ यथोचित सामग्रियात पूजन एवं श्री सांब सदाशिव महाकालेश्वर देवता रुद्राभिषेक पूजन कर्म एवं यज्ञ हवन कर्म समय ये सारी पूजा अभी संपन्न कराई जाएगी। हमारे जो भी भक्तगण हैं उन सबके उपलक्ष्य में काम कामेश्वरी श्री ललिता त्रिपुर सुंदरी महाकालेश्वर एवं यज्ञ हवन संपन्न कराए जाएंगे। हमारा नाम पंडित धीरज मिश्रा है। मैं नैमिषारण्य में स्थित कालीपीठ मंदिर का प्रधान पुजारी और आचार्य हूँ। बोलो ललिता मैया की जय। हरि ओम। ओम केशवाय नमः, केशव पुनातुः। ओम नारायणाय नमः, नारायण पुनातुः। ओम माधवाय नमः, माधव पुनातुः। पुनातु पुण्डरीकाक्षाय ऋषिकेशाय नमः। हस्तौ प्रक्षाल्य। ओम अपवित्रः पवित्रो वा सर्वावस्थांगतो विवा या स्मृत पुण्डरीकाक्षं सा वायभ्यन्तरः शुचि। पृथिवी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धाराय मां देवी पवित्रं कुरु चासनम्। चिदरूपेण महामायी दिव्यतेजा समन्नुते तिष्ठ देव शिखा मध्ये तेजो वृद्धिं कुरु मे। हस्तौ प्रक्षाल्य। हरिः ओम। पवित्रेस्तौ वैष्णव्यौ सवितृवाः प्रसौत्पन्नां छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपते पवित्रपूतस्य यत्कामः पुने तच्छकेयम्। पवित्री धारणान्ते वैदिकतिलकं विधाय आदित्यावसो रुद्रा विश्वे देवामृतकला तिलकं तो प्रियक्षन्तो धर्मकामार्थसिद्धयेत। हस्तौ प्रक्षाल्य दक्षिणहस्ते पुष्पक्षज्वलं गृहीत्वा श्रीललिता महात्रिपुरसुन्दरी राजराजेश्वरी जगत् अधिष्ठात्री मां भगवती कामकामेश्वरी देवताः ध्यानम्। बड़े ही भाव से हम राजराजेश्वरी माँ भगवती श्री ललिता अम्बा एवं माता काम कामेश्वरी का बड़े ही भाव से अष्टभु वैकुंठ नैमिषारण्य की पावन धरा से हम आप सभी भक्तों को निमित्त से माँ भगवती को पुष्पक्षत अर्पित करेंगे। हाथ जोड़ करके आप सभी वहाँ से माँ भगवती का ध्यान स्मरण करेंगे। हरे अम्मा स्वस्ति न इंद्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु बृहस्वां मरुतः प्रसीनमातरः शुभं मानो विदते कुजगमय अग्निर्जीवामनवासुरचसु विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः शृणुयाम देवा मासभृद्राः वैदं यदायो तदमिन्नु सरदो अन्ति देवायत्राणशकराजरशन्तनोन्नम्मा पुत्रासो यत्र पितरो भवन्ति मानो मर्यारीरिखतायुर्गन्तोः अन्तरिक्षमादृतिमाता स पिता स पुत्रा विश्वे देवा अदितिः पञ्चजना अदिति जातमादित्यं शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापा शान्तिरौषधया शान्ति वनस्पतया शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिरेव शान्ति सामा शान्तिरेधि यतो यथा समीहसे ततो नो अभयं कुरु सन्ना कुरु प्रजाभ्यो भयन्ना पशुभ्यः। हरिः ॐ गणानान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियापतिगुं हवाम निधीनान्त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमात्वमजासि गर्भधम अम्बे अम्बिके अम्बालिके नमानयति कश्चन ससते स्वकाः सौभद्रिकां काम्पीलवासिनीं राजराजेश्वरी श्री महात्रिपुरसुन्दरी कां कामेश्वरी देव्यै नमः। ध्यानार्थे हस्तोक्षतपुष्पाणिं समर्पयामि। बोलिए राजराजेश्वरी श्री ललिताम्बा माता की जय हो। अथस्य सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। ॐ लक्ष्मीनारायणाभ्यां नमः। ॐ उमामहेश्वराभ्यां नमः। ॐ वाणीहिरण्यगर्भाभ्यां नमः। ॐ सचीपुरन्दराभ्यां नमः। ॐ मातृपितृचरणकमलेभ्यो नमः। ॐ इष्टदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ ग्रामदेवताभ्यो नमः। ॐ वास्तुदेवताभ्यो नमः। ॐ स्थानदेवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। ॐ सर्वतो भद्रमण्डलदेवताभ्यो नमः। ॐ राजेश्वरी राजराजेश्वरी जगत अधिष्ठात्री श्री ललिता महात्रिपुरसुन्दर्यै नमः। ॐ कामकामेश्वरी महादेव्यै नमः। ॐ षोडशमातृक्यै नमः। ॐ सप्तघृतमातृक्यै नमः। ॐ 64 योगिन्यै नमः। ॐ क्षेत्रपालदेवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। ॐ सर्वेभ्यो ब्रह्मणेभ्यो नमः। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। श्री जगदधिष्ठात्री महाम्बा राजराजेश्वरी पराम्बा जगदम्बा काम कामेश्वरी देव्यै नमः। आवाहित गौरी गणेश्वर्यादि नवग्रह देवताः ध्यानं समर्पयामि। अस्य इति संकल्पः। अरे। ॐ अस्य श्रीनीलकण्ठस्त्रोतस्य ब्रह्मा ऋषि अनुष्टुप् श्रीनीलकण्ठ सदाशिवो देवताः ब्रह्मा बीजं पार्वती शक्ति शिव इति कीलकं मम काय जीवरक्षणार्थे भुक्तमुक्तिसिद्ध्यर्थे चतुर्विधि पुरुषार्थ सिद्ध्यर्थे सकलारिष्टवनाशार्थे श्री परमेश्वर प्रीत्यर्थे च जपे विनियोगयः। ओम नमो नीलकंठाय श्वेत शरीराय सर्पमाला अलंकृत भूषणाय नमः। भुजंग परिकराय नागयज्ञोपवीताय नमः। अनेक काल मृत्यु विनाशनाय नमः। युग योगांत काल प्रलय प्रचंडाय नमः। ज्वलन्मुखाय नमः। दृष्टांकराल घोर रूपाय नमः। हों हों फट स्वाहा ज्वाला मुखमंत्र करालाय नमः। प्रचंडार्क सहस्रांशो प्रचंडाय नमः। कर्पूरा मोद परिमलांग सुगंधिताय नमः। इंद्रनील महानील वज्र वैडूर मणिमाणिक्य मुकुट भूषणाय नमः। श्री घोरास मूल मंत्राय नमः। सर्वे यजमानानाम ओम ह्रां स्फुर स्फुर ओम ह्रीं स्फुर स्फुर ओम ह्रूं स्फुर स्फुर अघोर घोरत रूपाय नमः। रथ रथ तत्र तत्र चट चट कह कह मद मद मदंदहनाय नमः। श्री घोरास मूल मंत्राय नमः। सर्वे यजमानानाम ज्वलन मरण भय क्षय हुं फट स्वाहा अनंत घोर ज्वर मरण भय कुष्ठ व्याधि विनाशनाय नमः। शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय नमः। अपस्मात् भूत बेताल कुष्मांड सर्वग्रह विनाशनाय नमः। मंत्रा कुष्ठ करालाय नमः। सर्वावध विच्छेदाय नमः। होम होम फट स्वाहा। आत्ममंत्र सुरक्षाय नमः। ओम ह्रां ह्रीं ह्रूं नमो भूत जामर ज्वालावास भूतानां 12 भूतानां 13 भूतानां 15 डाकिनानां हनहन दादा नासय नासय एकाहिक द्वाहिक चतुराहिक पंचाहिक व्याप्ताय नमः। आपादानक सन्निपात वातादि हिकवा कफादि कास श्वासादिकम दह दह छिंद छिंद श्री महादेव निर्मित स्तंभन मोहन वस्याकर्षणो उच्चाटन कीलन उद्यासन इति खट कर्म विनाशनाय नमः। अनंत वासुक तक्षक कर्कूटक शंखपाल विजय पद्म महापद्म एलापत्र नाना नागानाम कुलकादि विषम छिंद छिंद भिंद भिंद प्रवेशय प्रवेशय शीघ्रम शीघ्रम हुम हुम फट स्वाहा। चौर मृत्यु ग्रह व्याघ्र सर्पादि विष भय विनाशनाय नमः। मोहन मंत्राणाम आकर्षण मंत्राणाम परिविद्या क्षेत्र मंत्राणाम ओम ह्रांग ह्रीं ह्रूं कुल लिंग लिंग छंग कुंग कुंग होंग होंग फट स्वाहा। नमो नीलकंठाय नमः। सर्वग्रह विनाशनाय नमः। सर्वे यजमानानां श्री ललिता महात्रिपुर सुंदरी राज राजेश्वरी देव्यै नमः। काम कामेश्वरी देव्यै नमः। सर्वत्र सर्वदेवता महाकालेश्वर देवता कृपा प्राप्ति कामनार्थ अथ ध्यानं महाकालेश्वर देवताभ्यो नमः समर्पयामहे। अस्य संकल्पः। हरि ओम हरि ओम हरि ओम। विष्णोर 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 नमः परमात्मने विष्णुराज्ञः प्रवर्तमानस्य अद्य ब्राह्मणो द्वितीय प्रार्धे श्री श्वेत बाराह कल्पे वैवस्वत मनवंतरे अष्टाविंशतमे कलयुगे कल प्रथम चरणे जम्मू द्वीपे भारत खंडे आर्यावर्तैक देशे वर्तांतर्गते परम पवित्र नैमिषारण्य क्षेत्रे काली पीठांतर्गते मासानां मासत्तमे मासे महामंगल प्रतिमासे माघ मासे शुभे शुक्ल पक्षे शुक्लापर्ण्यां तिथौ पूर्णिमायां तिथौ पुख्य नक्षत्र प्रीति योग विष्टिभद्रकरण भवकरण रविवासरान्वितायां कर्क राशिस्थौ चंद्र मकर राशिस्थौ सूर्य शिशिर ऋतौ सूर्य उत्तरायण शुभकृत कालयुक्त नाम संवत्सरेण श्रुति स्मृति पुराणोक्त पुण्य फल प्राप्ति कामना आदि दिवसे सायंकालीन समय तस्य स्वाति नामन्यः यजमानस्य नेतां गोत्रोत्पन्नोऽहम् प्रणव कुमार सुबोध शुक्ला नामन्यः यजमानस्य कुत्सस गोत्रोत्पन्नोऽहम् सुबोध शिव कुमार शुक्ला नामन्यः यजमानस्य कुत्सस गोत्रोत्पन्नोऽहम् प्रियल प्रणव कुमार शुक्ला नामन्यः कुत्सस गोत्रोत्पन्नोऽहम् कविशा प्रणव कुमार शुक्ला नामन्यः यजमानस्य कुत्सस गोत्रोत्पन्नोऽहम् रीता सुबोध शुक्ला नामन्यः यजमानस्य कुत्सस गोत्रोत्पन्नोऽहम् जयदेव हिरेन्द्र दवे नामन्यः यजमानस्य भृगु गोत्रोत्पन्नोऽहम् सुब्रह्मण्यो रोहिणी नामन्यः ब्रखम गोत्रोत्पन्नोऽहम् सुब्रह्मणि रोहिणी ब्रखम नामन्यः यजमानस्य कौशिका गोत्रोत्पन्नोऽहम् समीक्षा बोरेले नामन्यः यजमानस्य बोरेले गोत्रोत्पन्नोऽहम् स्वप्ना के नामन्यः यजमानस्य पैडीबाला गोत्रोत्पन्नोऽहम् प्राजकत्ता गोस्वामी नामन्यः यजमानस्य कश्यप गोत्रोत्पन्नोऽहम् ब्रखाल पेडारकर नामन्यः यजमानस्य अमुक गोत्रोत्पन्नोऽहम् चिरागचंद्रा वदन जानी नामन्यः यजमानस्य उपमन्य गोत्रोत्पन्नोऽहम् अपर्णा चिराग जानी नामन्यः यजमानस्य अमुक गोत्रोत्पन्नोऽहम् मनीष नामन्यः यजमानस्य कोधन गोत्रोत्पन्नोऽहम् रतन साहा नामन्यः यजमानस्य अलमयान गोत्रोत्पन्नोऽहम् कौशिकी साहा नामन्यः यजमानस्य अमुक गोत्रोत्पन्नोऽहम् प्रवीण नामन्यः यजमानस्य रिंदा गोत्रोत्पन्नोऽहम् अन्ना नामन्यः यजमानस्य अमुक गोत्रोत्पन्नोऽहम् उदयन सिंह नामन्यः यजमानस्य कश्यप गोत्रोत्पन्नोऽहम् गंती श्रीनिवास नामन्यः यजमानस्य पैडीपाल गोत्रोत्पन्नोऽहम् देवाशीष मंडल नामन्यः यजमानस्य कश्यप गोत्रोत्पन्नोऽहम् मार्को क्लाउडियो कोराडी नामन्यः यजमानस्य कश्यप गोत्रोत्पन्नोऽहम् प्रणव कुमार सुबोध शुक्ला नामन्यः यजमानस्य तस्य सुबोध शिव कुमार शुक्ला नामन्यः यजमानस्य प्रियल प्रणव कुमार शुक्ला नामन्यः यजमानस्य। कविशा प्रणव कुमार शुक्ला नामन्य है जमानस्य रीता सुबोध शुक्ला नामन्य है जमानस्य कुत्सत गोत्रोत्पन्नोहम तस्य जयदेव हिरेंद्र दवे नामन्य है यजमानस्य भृगु गोत्रोत्पन्नोहम बीबी बालकृष्ण शर्मा नामन्य है यजमानस्य अत्रेयसा गोत्रोत्पन्नोहम गणेशा SKS Rao नामन्य है यजमानस्य भरद्वाज गोत्रोत्पन्नोहम ओमकार गणेशा राव नामन्य है यजमानस्य भरद्वाज गोत्रोत्पन्नोहम सीमंती दत्ता नामन्य है यजमानस्य कन्या कौशिक गोत्रोत्पन्नोहम संबल दत्ता नामन्य है यजमानस्य कन्या कौशिक गोत्रोत्पन्नोहम श्रीनिवास मद्दीनेनी नामन्य है यजमानस्य एनुमेल्ला गोत्रोत्पन्नोहम सौरभ गुप्ता नामन्य है यजमानस्य सिंगल गोत्रोत्पन्नोहम राघव शर्मा नामन्य है यजमानस्य मधु शर्मा नामन्य है यजमानस्य नरेश शर्मा नामन्य है यजमानस्य यश शर्मा नामन्य है यजमानस्य तस्य मेहरा सन्निध ब्राह्मण गोत्रोत्पन्नोहम महेश जी नामन्य है जमानस्य अमुक गोत्रोत्पन्नोहम राजीव सक्सेना नामन्य है जमानस्य स्वाति सक्सेना नामन्य है जमानस्य कश्यप गोत्रोत्पन्नोहम श्री संजीव कट्टरमल नामन्य है जमानस्य कश्यप गोत्रोत्पन्नोहम श्रीमती ज्योत साहनी नामन्य है जमानस्य कश्यप गोत्रोत्पन्नोहम श्री दीपक गुप्ता नामन्य है जमानस्य कश्यप गोत्रोत्पन्नोहम अनुराग अग्रवाल नामन्य है जमानस्य मित्तल गोत्रोत्पन्नोहम आरती अग्रवाल नामन्य है जमानस्य मित्तल गोत्रोत्पन्नोहम जस्सुला सुब्बा रायुड्डू नामन्य है जमानस्य काश्यपासा गोत्रोत्पन्नोहम शर्मिला कुशाल पाटिल नामन्य है जमानस्य कश्यप गोत्रोत्पन्नोहम नीलाजन सहा नामन्य है जमानस्य अलीमन गोत्रोत्पन्नोहम श्वेतलाना आस्था नामन्य है जमानस्य कश्यप गोत्रोत्पन्नोहम इंद्रजीत सिंह नामन्य यजमानस्य सांडिल्य गोत्रोत्पन्नोहम देवयांश धर्मेंद्र कुमार जैन नामन्य है जमानस्य चौराडिया गोत्रोत्पन्नोहम सनी बुलडोर नामन्य है यजमानस्य कश्यप गोत्रोत्पन्नोहम संपूर्ण परिवारस्य कल्याणार्थ हेतुवेः अभीष्ट कामना सिद्ध्यर्थम कायिक वाचिक मानसिक त्रिविध तापोशमनार्थम श्री महाकाली महालक्ष्मी महासरस्वती देवता प्रीत्यर्थम सर्व अरिष्ट सूर्यादि नवग्रह देवता शांत्यर्थम शुभ फल प्राप्ति कामनार्थ अप्राप्त लक्ष्मी प्राप्त्यर्थम लक्ष्मी चिरकाल संरक्षणार्थ सर्वे यजमानानां पद प्रतिष्ठा मान सम्मान ऐश्वर्य लक्ष्मी प्राप्ति कामनार्थ एवं सर्वे यजमानानां शत्रु पराजय कामनार्थ एवं सर्वे यजमानानां राज राजेश्वरी जगत अधिष्ठात्री श्री ललिता महात्रिपुर सुंदरी कृपा प्राप्ति कामनार्थ तस्य सर्वे यजमानानां काम कामेश्वरी भगवती श्री महाकालेश्वर देवता कृपा प्राप्ति कामनार्थ अद्य अस्मिन् समये गणपति नवग्रह कलश वरुण देवताः तस्य श्री राजराजेश्वरी मां भगवती श्री ललिता त्रिपुर सुंदरी काम कामेश्वरी माता तस्य श्री महाकालेश्वर देवताः अस्मिन् समये यथा यथा सामग्र्या द्वारा पूजन कर्म कर्मण समय सर्वे यजमानानां संपूर्ण परिवारस्य कल्याणार्थ हेतवेः तस्य सभी अभीष्ट कामना सिद्ध्यर्थम अद्य अस्मिन् समये संकल्पं च अहं प्रतिज्ञां करिष्यामि। हरिः ओं जाग्रतौ दूरमुदैति दैवन्त्यत सुप्तस्या तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु संकल्प सिद्धिरस्तु। बोलिए राजराजेश्वरी जगदीशात्री भगवती श्री ललितांबा परांबा जगदम्बा माता की जय हो। काम कामेश्वरी भगवती मैया की जय हो। अब हम बड़े ही भाव से हाथ जोड़ करके श्री गणेश भगवान का ध्यान करेंगे। ओम मंगलपतये नमः। प्रणम्य शिरसा देवं गौरीपुत्र विनायकं भक्तावासं विस्मरे नित्यम् आयु कामार्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजानन द्वादशैतानि नामानि सन्धिं या पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपे गणपति स्तोत्रं खलविडमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशया। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादता। ओं गं गणपतये नमः। गणपति देवताभ्यो नमः। लंबोदरं परमसुन्दरमेकदन्तं। रक्ताम्बरं त्रिनयनं परमं पवित्रम् उद्दद्दिवाकर निभोज्ज्वलकान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। गङ्गणपतये नमः। गणपतिदेवताभ्यो नमः। आवाहयामि स्थापयामि सम्पूजयामि नमः। नमः कल्याणवृद्धि प्रीयन्तां नमः। ॐ गङ्गौर्यै नमः। हेमाद्रितनयां देवीं वरदां शङ्करप्रियां लम्बोदरस्य जननीं गौरीम् आवाहयाम्यहं। गङ्गौर्यै नमः। गौरी दिव्ये नमः। आध्याये ध्यानं हस्तक्षतपुष्पाणिं समर्पयामि। बोलिए श्री राजराजेश्वरी जगत शास्त्री भगवती पराम्बा जगदम्बा माता की जय हो। पद्यराग प्रतीकासां त्रिनेत्रां चन्द्रशेखरां नवरत्नलसद्भूषा आभूषितापादमस्तकां पाशां कुसौ पुष्पसरां ददतीं पुण्ड्रचापकां पूर्णतारुण्यलावण्यं तरङ्गायति कलेवराम् स्वसमानाकारवेशकामेशासलेश सुन्दराम्। ॐ श्रीराजराजेश्वर्यै ध्यानार्थे हस्तपुष्पाणिं समर्पयामि। ॐ गङ्गणपतये नमः। पाद्योपाद्यं हस्त्योवर्घं सर्वाङ्गे स्नानीयं जलं समर्पयामि। पत्रान्तेः अक्षतं पुष्पं समर्पयामि। गन्धं समर्पयामि। चन्दनस्य महत्पूर्णं पवित्रं पापनाशनम् आपदाय हरते नित्यं लक्ष्मी तिष्ठत् सर्वदा। गन्धं समर्पयामि। गन्धाक्षतं समर्पयामि। माल्यादीन सुगन्धेन मालित्यादीन वै प्रभु मया हतानि पुष्पाणि पूजार्थं प्रतिगृह्यतां नमः। ॐ गङ्गणपतये नमः। गणपतिदेवताभ्यो नमः। पुष्पं समर्पयामि। पुष्पान्तेः अथ श्री सूर्यादि नवग्रह देवताभ्यो नमः। ध्यानं ब्रह्मा मुरारी त्रिपुरान्तकारी भानो शशि भूषित बुधश्च गुरुश्च शुक्र शनि राहु केतव सर्वे ग्रह शान्तिकरा भवन्तु। सूर्यादि नवग्रह देवताभ्यो नमः। ध्याय ध्यानमस्तु चतुष्पाणिं समर्पयामि। सूर्यादि नवग्रह देवताभ्यो नमः। पाद्योपाद्यं हस्त्योवर्घं सर्वाङ्गे स्नानीयं जलं समर्पयामि। ॐ वस्त्रोपवस्त्रं समर्पयामि। वस्त्रोपवस्त्रान्तेः गन्धं समर्पयामि। गन्धाक्षतं समर्पयामि। माल्यादीन सुपुष्पं समर्पयामि। माल्यादीन सुगन्धेन मालित्यादीन वै प्रभु मया हतानि पुष्पाणि पूजार्थं प्रतिगृह्यतां नमः। पुष्पं पुष्पमाल्यां समर्पयामि। पुष्पमाल्यानान्तेः आवाहित सर्वदेवताः धूपान्ते धूपं दर्शयामि। धूपान्ते हरिः ओम्। ब्राह्मणस्य मुखमासीत् बाहुराजन्या कृता वैश्याः शूद्रो धूपं दर्शयामि। धूपान्ते प्रत्यक्ष दीपं दर्शयामि। ॐ चन्द्रमा मनसो जात चक्षो सूर्यो जायत श्रोत्रादवायुश्च प्राणश्च मुखादग्निरजायत। प्रत्यक्ष दीपं दर्शयामि। साज्यं च वर्तिसंयुक्तं बन्धिना योजितं मया दीपं गृहाण देवेशी त्रैलोक्यं तिमिरापहम्। ॐ जगत् अधिष्ठात्री राजराजेश्वरी भगवती महात्रिपुर सुंदरी श्री ललितांबा भगवती माता देव्यै नमः। बोलिए ललितांबा माता की जय हो। सूर्याद सबका। हरि ओम। नमस्ते परमेशानि ब्रह्मरूपे सनातनी सुरासुर जगद्वन्द्यै कामेश्वरी नमोस्तुते। श्री कामेश्वरी ध्यानम्। नमस्ते परमेशानि ब्रह्मरूपे सनातनी सुरासुर जगद्वन्द्यै कामेश्वरी नमोस्तुते। अनादि परमा विद्यां देहिनां देहधारिणीं त्वमेवासि जगद्वन्द्यै कामेश्वरी नमोऽस्तु ते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधश्च निद्रा च कामेश्वरी नमोऽस्तु ते। हरिं नमस्ते परमेशानि ब्रह्मरूपे सनातनि सुरासुरजगद्वन्द्यै कामेश्वरी नमोऽस्तु ते। ॐ ऐं ह्रीं आगच्छ कामेश्वरी यक्षिणी क्लीं स्वाहा। नमस्ते परमेशानि ब्रह्मरूपे सनातनि सुरासुरजगद्वन्द्यै कामेश्वरी नमोऽस्तु ते। कामेश्वरी नमोऽस्तु ते। हरिः ओम्। ह्रां ह्रीं कामेश्वर्यै नमः। ह्रां ह्रीं कालिके घोरदृष्टे रुधिरप्ररुधिरपूर्णवक्रे रुधिरावर्तिस्तन् मम सर्वशत्रुन् खादै खादै हिंत्र हिंत्र मारे मारे भिन्दि भिन्दि छिंदि छिंदि उच्चाटय उच्चाटय बिंद्रावय बिंद्रावय सोसय सोसय स्वाहा। रांग ह्रीं कराय मदी शत्रुन समर्दय स्वाहा। के जग जय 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 किर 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 किट किंट मर्द मर्द मोहय मोहय हर हर मम रिपुन ध्वंस ध्वंस भच त्रोटय त्रोटय यातु धानिका चामुंडा सर्वजनान राजपुरुषान स्त्रिया मम कुरकुर आस्वनगजान दिव्यकामिनी पुत्रान राजश्रियं दे दे नूतन नूतन धान्यम धानम यच्छ रच्छ छां क्षीं छुं छं छौं छं छः स्वाहा। हरि ओम मा श्री मा कामै काम कामेश्वरी देव्यै नमः। नमस्ते परमेशानि ब्रह्मरूपे सनातनि सुरासुरजगद्वन्द्यै कामेश्वरी नमोऽस्तु ते। न ते प्रभावं जानन्ति ब्रह्माद्या त्रिदशेश्वरा प्रसीद जगतामाद्यै कामेश्वरी नमोऽस्तु ते। अनादि परमा विद्या देहिनां देहधारिणीं त्वमेवासि जगद्वन्द्यै कामेश्वरी नमोऽस्तु ते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधश्च निद्रा च कामेश्वरी नमोऽस्तु ते। त्वमाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि कामेश्वरी नमोऽस्तु ते। दुर्वत्तवृत्त संहृतिं पापपुण्यफलप्रदे लोकानां तापसंहर्ति कामेश्वरी नमोऽस्तु ते। त्वमेका सर्वलोकानां सृष्टिस्थित्यन्तकारिणीं करालवदने काली कामेश्वरी नमोऽस्तु ते। प्रपन्नार्तिहरे मातः सुप्रसन्न मुखाम्बुजे प्रसीद परमे पूर्णे कामेश्वरी नमोऽस्तु ते। त्वामाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्वात्री कामेश्वरी नमोऽस्तु ते। शुद्ध ज्ञानमये पूर्णे प्रकृतिः सृष्टि भाविनी त्वमेव मातर्विश्वेशी कामेश्वरी नमोऽस्तु ते। श्री कामेश्वरी देव्यै नमः। राजराजेश्वरी जगत अधिष्ठात्री महामाई भगवती श्रीललितांबा परांबा जगदम्बा माता की जय हो। आदिशक्ति श्री महामाई भगवती राजराजेश्वरी जगत अधिष्ठात्री परांबा जगदम्बा माता की जय हो। सिंदूरारुण विग्रहां त्रिनयनां माणिक्यमौले स्फुरत् तारानायक शेखरामभिस्मित मां पीनवच्छोरुहां पाणिभ्यामय पूर्णरत्नचषकं रक्तोत्पलं बिभ्रति सौम्या रत्नघटस्थध्यायेत्। सौम्या रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापम् अणिमाधिविराव्रतां मयूखैरहमित्यैव विभावये भवानीम्। ध्यायेत् पद्यासनस्थां विकसितवदनां पद्यपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितसद्येम पद्यावराङ्गीं सर्वालङ्कारयुक्तां सततं भयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदायिनीम्। सकुकुम विलेपनामलिकचुम्बिकस्तूरिकां समन्दहसितेक्षणां ससरचापपाशाङ्कुशाम् अशेषजनमोहिनी मरुणां माल्यभूषाम्बरां जपाकुसुम्भासुरां जपविधौ स्मरेदम्बिकाम्। श्रीमहाललिता देव्यै नमः। राजराजेश्वर्यै नमः। जगत् अधिष्ठात्र्यै नमः। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्ड सम्भूता देवकार्यसमद्युता उद्यत भानुसहस्रावात दुर्बाहो समन्वता रागस्वरूपपासाडा क्रोधाङ्काराङ्कुशोज्ज्वला मनोरूपच्युकोदण्डा पञ्चतन्मात्र सायिका निजारूढा प्रभापूरा मज्जद्ब्रह्माण्डमण्डला चम्बका शोकपुन्नागा सौगन्धेकलसत्कचा कुरविन्दामलिस्त्रेणीकरत्तोटिरमण्डिता अष्टमी चंद्र बिभ्राजादलिकस्थलशोभिता मुखच्चन्द्रकलङ्कावा प्रपनाभिविशेषिका वदने स्मरण माङ्गल्याग्रहतोरणचल्लिका भक्तलक्ष्मी परिवाहा चरणहीना नमचम्पकपुष्पावा वनासादामण्डविराजिता ताराकान्तितिरस्कारी नासाभरणभासुरा कदम्ब मञ्जरी गुप्तकर्णपूरमनोहरा ताडङ्गायुगुलीभूतपनोतमुण्डमण्डला पद्यरागशिलादर्श परिभाविकपोलभुवनविन्द्रम्बबिम्बश्रीण्यङ्क्वारी धनच्छदा शुद्ध विद्याङ्कुराकारा द्विजपङ्क्तियोज्ज्वला कर्पूरवीटिकामोद महाकृष्णदिगन्तरा निजस्सल्लापयाधानिमनिर्मुक्तसञ्चमी मन्द्रिस्वा प्रभापूरा मच्चित् कामे समानसा अनाकलित सादृढ्यमुखं सुरायिजा कामे सुबद्धमाङ्गल्यं शूद्रशोभितकन्दरा कनकाङ्गकदकेयूरावाणी अवजान्युता रत्नगैवचिन्ताकलोलमुक्ता फलन्नुता कामेश्वर प्रेमरत्न मणिप्रते पुलस्तनि नाभ्यालवालरोमालिलिता फलकुचद्वै लक्षरोमलताधारतमुन्ने मध्यमा स्तनभारतलस्मद्यपुट्टकबन्धबलित्रयः अरुणारुणकौसुम्भ वस्त्रभास्त्वत्कटीतटी रतरणत्किङ्कळकारम्य सनादामभूषितः कामेश ज्ञात सौभाग्य मार्दवो रुद्वयान्वित मणिक्यामुकटाराज्यानुद्रय विराजितः इन्द्रगोपपरिक्षिप्त स्मरणतूलाभलिङ्गिका तूलकुल्फा कुर्मपृष्ठ जयिष्णु प्रदान्विता नकदेदितसञ्चन्द मञ्जनद्मतमोगुणा तद्विद्यप्रभाजाल पराकृतसरोरुहा सिञ्जारामणिमञ्जरी मण्डितत्रिपदां दामराली मन्दकमुना महारामन्यसेविता सर्वारुणानमादाङ्गी सर्वाभरणभूषिता शिवाकामेश्वरङ्गरस्था शिवसाधीनवल्लभा सोमरोमन्द्रसङ्गता श्रीमन्दकर्णायिका चिन्तामणिभ्रतस्था पद्य ब्रह्मासनस्था महापद्यावटी कटिसन्ता कदम्ब वनवासिनी सुधा सागर मध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्गाता स्तूनमाधुभण्डासुरोनुक्ता शक्तिसेनासमन्विता सम्पद्ग्रहण समारूढा सुन्दरवज्रसेविता अश्वारुणाधिष्ठाति कोटि कोटि प्राप्ता चक्रराजरसारूढा सायुध पुरस्कृता देवचक्रधारूढा प्रतिनुसेविता कृष्णचक्रधारूढा दण्डनानाथा पुरस्कृता ज्वालामानिक्षाभिमध्यगां भण्डसैन्यमध्योदुक्ता शक्तिर्विक्रमहर्षिता नित्या पराक्रमामूढा नित्यमस्कादा भण्डपुत्रवोदुक्ता बाला विक्रमनन्दा मन्त्रिभ्रमरता सिंहदोते सुगोता विशुक्रपारहणवाराही वीरनन्दिता कामेश्वरमुखालोक कल्पित श्रीगणेश्वरा महागणेश निर्भिन्नयन्त्रहर्षिता भण्डा सुरेन्द्रनिर्मुक्त शस्त्रप्रत्यस्त्रवस्त्री वर्षणीकरालुङ्गलेनुकतपन्नादसाकृते महापाशुकता कामेश्वराङ्कृतनिस्तग्धा भण्डासुरसुन्निका ब्रह्मोपेन्द्र महेन्द्रादि देवसन्तवैभवा हरीन्द्रादिकृता सञ्जीवनौषधौ श्रीमद्यगवाकूटस्सुखासुरूपङ्कपङ्कजा। कंठाद्याकटपर्यंत मध्यकौटस्वरूपणे शक्तिकौटैकतापन्न कट्टधो भागधारिणी मूलतंत्रात्मा मूलकूटत्र कलेवरा कुलामृतैकरसिंहा कुलसंकेतपालिनी कुलांगना कुलांतस्था कौर्णी कुलयोगिनी कुला समयान सत्ता समयाचार तत्परा मूलाधारैक निलया ब्रह्मग्रंथि विभेदना मणिपूरांतर्वृता विष्णुग्रंथि विभेदिनी आज्ञा चक्रतारता रुद्रग्रंथि विभेदिनी सहस्राराम्बुजारूढ़ा सुधासारा विवर्तनी तटिलंगा समाराध्य कट्टपुरोगणिता महाशक्ति कुंडलिनी वसंत तृणीयसी भवानी भावनागम्या भवारण्य कुठारिका भद्रप्रिया भद्रमूर्तिर्भक्त सौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवत्स्या भयापहा सांभवी शारदाराध्या सावर्णी सर्वदायिनी सांकरी श्रीकरी साध्वी शरच्चंद्र निभान्ना सातोदरी शांतिमती निराधारा निरंजरा निर्लेपा निर्मला नित्या निरंकारा निराकुला निर्गुणा निष्कला शांता निष्कामा निर्पुल्लभा नित्यमुक्ता निर्विकारा निस्मृता निराश्रया नित्यशुद्धा नित्यबुद्धा निर्विद्या निरंतरा निष्कारणा निष्कलंका निरूपा नित्रा नीरागरागमतनी निर्मदा मदनाथनी निश्चिंता निरंकारा निर्मोहा मोहनाथनी नीरागरागमतनी दूर रखो नीरागरागमतनी निर्मदा मदनाथनी निश्चिंता निश्चिंता निरहंकारा निर्मोहा मोहनाशिनी निर्ममामताहंत्री निष्पापा पापनाशिनी निष्क्रोधा क्रोध समनी निर्लोभा लोभनाशिनी निष्क्रोधा क्रोध समनी निर्लोभा लोभनाशिनी निसंशया संसंग्री निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा निस्तुला नीलचिकुरा निर्पाया निरंतया दुर्लभा दुर्गमा दुर्गा दुःखहंत्री सुखप्रदा दुष्टदूरा दुराचारा समनी देव दोषवर्जिता सर्वज्ञा सान्द्र करुणा सामानाधिकवर्जिता सर्वशक्तिमयी सर्वमंगला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमंत्रस्वरूपिणी सर्वयंत्रात्मा सर्वतंत्ररूपा मनोन्मनी माहेश्वरी महादेवी महालक्ष्मी रमणप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्वा महाशक्तिर्महारति महाभोगा महासौर्या महावीर्या महाबला महाबुद्धिर महासिद्धिर महायोगेश्वरेश्वरी महातंत्रा महामंत्रा महायंत्रा महासना महायाक्रमाराध्या महाभैरव पूजिता माहेश्वर महाकल्प महातांडव साक्षिणी महाकामेश महिषी महात्रिपुर सुंदरी चतुर्कष्टफला चतुर्कष्टफलापति महाचतुर्योगिनी सेविता मनुविद्या चंद्रविद्या चंद्रमंडल मध्यगाचार रूपाचार वासाचार चंद्रतलकराचराचर जगन्नाथा चक्रासन केतना पार्वती पुत्रेणा पद्राक्ष समप्रभा पंचप्रेतासरासीना पंचब्रह्मस्वरूपिणी चिन्मयी परमानंदा विज्ञाना घनरूपिणी ध्यान ध्यान देवतो धर्मा धर्म विश्वरूपा जागरणी सपत्नी देश सात्मिका सुक्ता व्रतज्ञा तूर्या सर्वा विरुद्धा सुकृष्टि ब्रह्मरूपा गोपत्री गोबंधरूपिणी संगारिणी रुद्रूपा तिरोधारा करीसुरी सदाशिवानुग्रता पंचकृत्य परायणा भानुमंडल मध्यस्था भैरवी मुखमालिनी पद्यासना भगवती पद्मनाभ महोदरी उन्मेषिनी सुपत्न्य विभिन्न प्रभवनावली सहस्रश्रेष्ठ पद्मना सहस्राक्षी सहस्रपात ब्रह्मकीटजन्य प्रवरणाश्रम विधायिनी निजारूढ़ा ज्ञानरूपा पुण्या पुण्य फलप्रदा श्रुतिमंत सुंदरी कृत प्राप्त धूलिका सकला सुमंत मुक्त कृष्णा प्रसार्थ प्रदा पूर्णा भगनी भुवनेश्वरी अंबिका नादिनी हरि ब्रह्मेन्द्र सेविता नारायणी नाद रूपा नाम रूप वर्जिता हिंकारी मति हृदय हेयोपाधि वर्जिता राजराजिता रागी राम्या राजीवलोचनी रंजनी रमणी राम्या रण किंकट रामारोकेन्दु वसनारति रूपार्ति प्रिया रक्षा करी रक्षणी रामा रमण लंपटा काम्या कामला रूपा कदम्ब शुभ प्रिया कल्याणी जगदी कंदा करुणा सागर संता कलावती कलालापा कांता कादम्बरी प्रिया वरदा वामनारायणा वारुणी मध्य विबला विश्वाधिका वेद विद्या विंध्याचलवासिनी विद्याधि वेदजन्नी विष्णु माया विलासिनी क्षेत्र स्वरूप क्षेत्रसी क्षेत्र क्षेत्रज्ञ पालिनी क्षयवृद्धि निर्मुक्ता क्षेत्रपाला समर्जिता विजया विमला वंद्या वंदार्जुन वत्सला भाग्वी विघ्ने वामकेशी बह्यमंडलवासिनी भक्ति कल्पतोखला पासो पासोमोतनी संकृता शिवासड्या सदाचार प्रवृत्तिका तापन्य संकृता महाचंद्रिका तारुणी सावाराध्य तरुमध्या तमोहा चिंतिता सर्वा तिंके स्वरूपिणी स्वात्मा विभूता ब्रह्मा धन्य शक्ति परावृत्ति पश्यन्ति ब्रह्मेदा मध्यामे ग्रीरूपा वर्तमान संगिका काम प्राणानी कृतज्ञा काम पूजा संग्रह संपूर्णादया जालंधर औरज्ञा पीठ निलया इंद्रमंडल वासिनी रहो याक्रमाराध्या रत्न प्रवृत्ता सद्या प्रसादिनी विश्वसाक्षिणी सत्यवर्धा कटंगुद गदिरा कुटुंबान पुरुषा नित्यकुंडा निरूपा निरूपा सुदायिनी नित्या घोरसी वारूपा श्रीकंठा धारिणी प्रभावती प्रभारूपा सत्या परमेश्वरी प्रभाकृत प्रभाकता व्यापिनी विधाकारा विद्या सविद्या स्वरूपिणी मुक्ता महाकावेशनम कुंदा हर्द कौमुदी भक्ता हर शिवदूती शिवाराध्या शिवमूर्ति शिवंकरी शिवप्रिया शिवपरा शिवश्रेष्ठा श्रेष्ठपिता प्रेया सुखाता मनोवाचक रोत्रा चिच्छक्ति श्वेतरारूपा जडशक्ति जडात्मिका गायत्री वाहृति संध्या द्विजवृन्दनिसेविता तत्त्वासना तत्त्वमयी पंचकेशान्तरिष्टानसी महिमा नित्य यवनावधास्तालिनी मदकुण्डकद्राक्षी मदपाटलकण्डभो चन्द्रघ्नजाति चाम्पिका कुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डलया कौल मार्गतत्परसेविता कुमारा गणनाथा तुष्टिपुष्टि धृतति शान्ति सुतिमती कान्तिरन्दिनी विघ्नशालिनी तेजोवनी त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नालिनी सुभ्रू शोभना सुरनायिका। कालकंठी कांतिमती शोभने सोत्पनोपने वज्रेश्वरी वामदेवी व्यवस्था उल्टा सिद्धेश्वरी सिद्धि विद्या सिद्धि माताय सत्वने विशुद्धि चक्र रक्तवर्णा खडवांगी अपाय सन्य प्रजातस्तास्कोलोकने अनाहताब्जनिलया श्यामा भावद्व्यादष्टोज्ज्वलक्षमारुधिरसन्ता कालत्र्यादिशोत्ता संतृप्तोदनमय प्रिया महावीरेन्द्र वरदा राकिन्याम्बासरूपिणी मणिपूराग्निलया वदनत्रय संयुता वज्राधिकाधोपेदडामद्याधूडारक्तवर्णामासुदाकुडादिन्मानसा समस्तभक्तिप्रदालोकन्यारूपिणी स्वादिदानुवादनस्तुक्रमणवरासुलध्यान संपन्ना पैतवर्णादकृतामदिनिष्ठा सुप्रसिद्धामदिन्यासमनुदातध्यानसुकृत्या काकनीरूपधारिणी मूलाधारमुक्तरुणयावक्तवसन्ताकुरातप्रसादवता निषेविता मद्दुग्धनाशक्ति साकन्याम्बा स्वरूपिणी आज्ञासकन्या शुक्लवर्णा कन्नारामज्ञासनास्ति मुख्या शक्तिसमन्विता हरिश्चन्द्रकृशाच हाकनी रूपधारिणी सहस्रापत्या सर्वसोपतिसंपिता सावृद्धा शुक्ल सन्तासमुखी सर्वोदन प्रतीचया क्रीं स्वाहा स्वधा मतिर्वेदा श्रुति स्मृति नुत्तमा पुण्यकीर्ति पुण्यलम्या पुण्यश्रवणकीर्ताबलोमातिन बन्धमोतिनी प्रमला वन्द्रोकारूपिणी विद्या विद्या समृद्धमूर्तिमग्र्यानत्यरूपा कालीं च समन्नि कात्यायनी कालहन्त्री कमलाक्ष्मीताम्बूलप्रदेशमणि मृगाक्षी मोहिनी मुख्यामणानी मतिरूपिणी नित्युक्ता भक्तिनिमन्त्री निखिलेश्वरी मैत्र्यादिवासराध्या महाप्रलय साक्षी पराशक्ति परानिष्ठा प्रज्ञानागणरूपिणी मातृपनालमत्ता मातृरूपिणी महाकैलासनिलया मृदुलृदा महनीयदया मूर्तिर्महाद्रवसायिनी आत्मविद्या महाविद्या श्री विद्या कामदेविता श्री कोटाक्षरी त्रिकोटा कामकोटिका कटाक्षरी शंकरी भूता कमलाकोटि सेविता श्रेष्ठा चंद्रमा बालचंद्र सुप्रा हृदयस्तार विप्राकादीपका दक्षाणी दैत्यंत्री दक्ष जीवनाथनी धरा नोट दीपाग्नि धरा सोडम गुरु मोहतन गुणमृतान मोहता गुणमन्नु हे देवी सीतंडी दादा धारागात रूपिणी प्रतिनुक्ता कलाधर नितमित्र कलात्मा कलानाथा कालभ्या प्रणोदने सदारम्रवाणी सप्त सभिता आदित्य सनयोत्मा परमा भावना कृते अनेक कोटि ब्रह्मांड जन्निधि विग्रह क्लिंकारी केवला गुह्या कैवल्य प्रद्वानी त्रिपुराज गुरुभ्या चंद्र गौरी बंधुता विश्वगर्भा तरुणगर्भा वराज धन्यकम्मा परिच्छेदा ज्ञानम ज्ञान विग्रह सर्विता सत्यानंद स्वरूपिणी लोपा मुक्तिता लीला कुंडमंडराध्यस्रा त्रिस्त्रिका विद्या त्रिवेद वर्जिता योगिनी योगदा योग्या योगानंद वसुंधरा इच्छा शक्ति ज्ञान शक्ति क्रियाशक्ति स्वरूपिणी सर्वाधार सुमृति अष्टमूर्ति त्रिलोकत्रय विधायिनी एकानी भूरूपा निर्देता स्वरूपिणी ब्रह्मति ब्रह्माणि ब्राह्मी ब्रह्मनंदा फलप्रिया भाता रूपा बृहत्मृता भावा वृद्धा साकाराध्या सुभागरी सोपरा सुभागति राजराजेश्वरी राजदायिनी राजवल्लभा राजलक्ष्मी कोसनाथा चतुरंगा बलमेश्वरी साम्राजदायिनी सत्यंदा सागर मेखला दीक्षा दिग्ने सर्वलोक संगति सर्वार्थी सावित्री सच्चिदानंद रूपिणी देशकाला परिच्छन्ना सर्वाधर्मोहिनी सरस्वती शत्रमणि गुह्याम गुह्यरूपिणी सर्वोपाधि मुक्ता सदाशिव प्रतिव्रता संप्रदश्वरी साध्वी गुरुमंडल रूपिणी कुलोत्रीण महाराज्ञा माया मधुपति मही क्लांबा गुरु राधा कोमली कांग्रे गुरुप्रिया स्वतंत्रा सर्वतंत्री सत्यरामूर्तिकारूपिणी सर्गादि समाराध्या शिव ज्ञान प्रदायिनी नित्यकानंद प्रेमनंदा प्रियंकरी नामाभरण प्रीत्यानंद विद्यानटेश्वरी मिथ्याजगतिष्ठाना मुक्ता मुक्ते रूपिणी लास्य प्रियालयकरी लज्जारंभादिवंदिता भवदा वृष्टि पापान्यदवाना दौर्भाग्यतुलवातुनादरा बर्वादि चंद्रिका भक्तिमाना लोकान्मत्रिमत्तुदा रुक्णाकुठारिका माहेश्वरी महाकाली महाग्रासा महातना अपर्णा चंडिका चंडमुंडा सुरनिशोधिता चराचरात्मिका सर्वलोके विश्वरूपिणी जगद्वात्री सबका त्र्यंबका दुर्गुणात्मिका सर्वा पुरोधा शुद्धा जपा पुष्पनिवानि घटति ओजोवती द्युतिद्रा यज्ञरूपा प्रियपुत्रा दुराराध्या दुरारक्षा पाटले कुसुमप्रिया महती मेरुनिलया मंदार कुसुमप्रिया वीराराध्या विराट रूपा विरजा विशतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्तण्ड भैरवाध्या मन्त्रिणीन्यस्तराजध्यो त्रिपुरेशी जयत्सेना निस्त्रयं गुद्यां वरापरा सत्या ज्ञानन्दारोपणा सामरस्य परायणा कपर्दिनी कलामला काल दुःखामरूपिणी कलानाधिक्या काव्यकला रासज्ञा रजविभूति पुष्टा व्रतरा पूज्या पुष्कारा पुष्पा प्रयोजिता परन्दरा परमाणु परत्परा सहस्रा पासन्ति परमन्त्र विवधि मूर्ता मूर्ता नितृप्ता मुनिवान संगीता सत्यव्रता सत्यरूपा सन्वासन सति ब्रह्माणि ब्रह्मजनी बहुपापदात्री प्रसन्नी पंचलज्ञा प्रतिष्ठा प्रज्ञापनी प्राणदानी प्राणेश्वरी प्राणदात्री पंचपीठ रूपिणी विश्वकला विक्ता वीरमाता प्रेम मुकुंदा मुक्तकलीला मूल विग्रह रूपिणी भावाज्ञा भरवग्नि पंचक्रोधनी छंदाधारा सास्तारा वंद्राधारा दलोदरी उदित वैवा परमनुरा दरुद्रया जगन्ना जन्म मृत्युजरारात्रि प्रश्नोधानी सर्वदुष्टा शांति कलमात्मिका गंभीरा गणातस्था करुता कनुरूपिणी कल्पादनी कशाकांता काष्ठ विग्रहा कार्य कारणा निर्मुक्ता कामे केल त्रिंगिता कर्कनकटाका लीला विग्रह धारणी अजाय मुक्ता मुक्ता चतुर्दशनी यंत्र समाराध्या बहिर्मुखो दुर्लभात्रयी त्रिगण निलया ललिता प्रमाणिनी निरामया निलांबा सर्वात्मा सौदा सती। संसार संसार बंधनग्रस्ता मध्यदा यज्ञप्रिया यज्ञमंत्री यजमान स्वरूपणे धर्माधाराधना दक्षादंधाने विश्वकारणे विश्वग्रासा विद्रुभावन वैष्णव विष्णु रूपिणी हरिओ निलया कुटस्था कुलका रूपिणी विनोदृष्टि निष्क्रियानाथ रूपिणी विज्ञान कला काल्या विदग्धा वेदनाथ तत्मे सर्वाधा रूपिणी साग्रमयी सौम्या सदा कुटुंबने स्वाभ्या समवादे स्वरवाणी स्वस्था समवादे धीरा धीर समर्था चैतन्य सर्वमाराध्या चैतन्य कुसुम प्रिया तदोदिता सदा तुष्टा तरुणा दित्य पाटला दक्षिणा दक्षिणाराध्या तरफ मुखामुजा कौलिनी केवलानि कृते श्रुता प्रिया शक्तिमती स्तुतिमती श्रुति सत्ता भैवा वारस्वनी मारुति महेशी मंगलाकृति विश्वमाता जगद्धात्री विशालाक्षी विराग्नि प्रकल्ला प्रमोदारा प्रमोदे मनोज्ञ व्योमकेशे विनाभावना वचनी कामेश्वरी प्रज्ञ पंचप्रेत पंचदायिनी पंचमे पंचभूतेशी पंचअंगोपचारिणी सास्वती सत्वीरा सर्वदा समतोहिनी धराधर सुता धान्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता सदात्मिका बंधु सुकार वक्का बाला लीलोर्चिता सुमंगली सुकरी शुभे सुवासिनी सुवासिनी आवृता शोभना सत्तमानसा बिंदु तृष्ण संयुक्ता पूर्वजात पुंगांगा दसम मुद्रा समाराध्या त्रिपुरी शंकरी ज्ञान मुद्रा ज्ञानगम्या ज्ञाने यज्ञ स्वरूपिणी योनि मुद्रा खंडेशी त्रिगुणांबा त्रिगुणना अनघाद्य भक्त चरित्रा वशिष्ठा प्रदायिनी अभ्यासातिश्चर्यादा घटद्धाविद्रूपिणी अब्बाज प्रसमूर्धकादि दीपिकावला गोपिता सुमरा सुमरा सुनो चक्राजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवसहस्ररूपिणी ललिताम्बिका एवं श्रीललितादिभ्यैराम्रासहस्राङ्गजगुविति श्री ब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीववागत्य संवादे श्रीललितारहस्रनामस्तोत्रकथनं नाम द्वितीयोऽध्यायः सम्पूर्णं। हरिः ओम्। अथ श्रीकाराजराजेश्वरी जगत् अधिष्ठात्री त्रिपुरसुन्दर्यै श्री राजराजेश्वरी जगत अधिष्ठात्री ललितांबा दिव्ये नमः। बोलिए काम कामेश्वरी भगवती ब्राह्मा जगदम्बा माता की जय हो। राजराजेश्वरी श्री ललितांबा माता की जय हो। पुष्पम। अब हम सही है ठीक। बोले काम कामेश्वरी श्री ललिता महात्रिपुर सुंदरी माता की जय हो। काम कामेश्वरी मैया की जय हो। अब हम सभी यजमानों की जो भी सामग्री है माता को अर्पण करने के लिए सभी के नाम और गोत्र से अलग अलग वो सब सामग्री माँ भगवती को अर्पण करेंगे। श्री संजीव कट्टरमल नामन्य यजमानस्य कश्यप गोत्रोत्पन्नोहम 5 कुमकुम माँ भगवती ललिता त्रिपुर सुंदरी राजराजेश्वरी समर्पयामि। प्रणव कुमार सुबोध शुक्ला नामन्य यजमानस्य कुत्सस गोत्रोत्पन्नोहम 1 सिंदूर माँ भगवती राजराजेश्वरी भगवती समर्पयामि। एक चला। लीला बहादुर खत्री नामन्य यजमानस्य कौंडिन्य गोत्रोत्पन्नोहम 1 सिंदूर माँ भगवती समर्पयामि। गणेशा केशराव भरद्वाज गोत्रोत्पन्नोहम 1 सिंदूर माँ भगवती समर्पयामि। सौरभ शुक्ला सांकृत गोत्रोत्पन्नोहम 1 सिंदूर माँ भगवती समर्पयामि। जेनिया दत्ता मुदगल्य गोत्रोत्पन्नोहम 1 सिंदूर माँ भगवती समर्पयामि। बी मुरलीधरन शिवा गोत्रोत्पन्नोहम 1 सिंदूर माँ भगवती समर्पयामि। रंत गोगाई कश्यप गोत्रोत्पन्नोहम 1 सिंदूर माँ भगवती समर्पयामि। कुमारी गुंजन अगनानी फुल विद्या मन्यथा गोत्रोत्पन्नोहम 1 सिंदूर माँ भगवती समर्पयामि। अविनाश नारखेड़े कपिल मुनि गोत्रोत्पन्नोहम 1 सिंदूर माँ भगवती समर्पयामि। मिली नायर नामन्य यजमानस्य जल ज्वाला गोत्रोत्पन्नोहम 1 सिंदूर फलम माँ भगवती समर्पयामि। मुंगी नयनी गोपिका नामन्यः यजमानस्य जल ज्वाला गोत्रोत्पन्नोहम 1 सिंदूर माँ भगवती समर्पयामि। कोमुल्ला वेंकटा शिवारमा प्रसाद कौंडिन्यस्य गोत्रोत्पन्नोहम 1 सिंदूर माँ भगवती समर्पयामि। माही वर्धन सिंह गुर्जर बागड़ी ना गोत्रोत्पन्नोहम माँ भगवती 1 सिंदूर समर्पयामि। अनिक दास नामन्य यजमानस्य कश्यप गोत्रोत्पन्न हम 1 सिंदूर फलम माँ भगवती समर्पयामि। मलिका सरकार देसाई कश्यप गोत्रोत्पन्न हम 1 सिंदूर फलम माँ भगवती समर्पयामि। उषा सिंह नामन्य कश्यप गोत्रोत्पन्न हम 1 सिंदूर माँ भगवती समर्पयामि। विश्व गोत्र नामन्य यजमानस्य कश्यप गोत्रोत्पन्न हम 1 सिंदूर माँ भगवती समर्पयामि। यतिन मंगेश आचेरकर नामन्य यजमानस्य अमुक गोत्रोत्पन्न हम 1 सिंदूर माँ भगवती समर्पयामि। राजीव सक्सेना नामन्य कश्यप गोत्रोत्पन्न हम 1 सिंदूर माँ भगवती समर्पयामि। सृजना मिश्रा वत्स गोत्रोत्पन्नो हम 1 सिंदूरम समर्पयामि। निरंजन राया कौशिक गोत्रोत्पन्नो हम 1 सिंदूरम समर्पयामि। अमित कुमार कश्यप गोत्रोत्पन्नो हम 1 सिंदूरम समर्पयामि। टाटा वेंकट कल्याण राम नामन्य यजमानस्य कौंडिन्यस्य गोत्रोत्पन्नो हम 1 सिंदूरम माँ भगवती समर्पयामि। किरण नायक नामन्य शिव गोत्रोत्पन्नो हम 1 सिंदूरम माँ भगवती समर्पयामि। विराज नामन्य हात्री गोत्रोत्पन्नो हम 1 सिंदूरम समर्पयामि। शरद शिखा स्वामी नामन्य शिव गोत्रोत्पन्नो हम 1 सिंदूरम समर्पयामि। नीलरंजन सह अलीमन गोत्रोत्पन्नो हम 1 सिंदूरम समर्पयामि। देवयांश धर्मेंद्र कुमार जैन नामन्य चौराडिया गोत्रोत्पन्नो हम 1 सिंदूरम समर्पयामि। मादीपल्ली विनील वांगा कौंडिन्य गोत्रोत्पन्नो हम 1 सिंदूरम माँ भगवती समर्पयामि। वांगा वेंकट लक्ष्मी नामन्य कौंडिन्य गोत्रोत्पन्नो हम 1 सिंदूर माँ भगवती समर्पयामि। मादीपल्ली विनील वांगा कौंडिन्य गोत्रोत्पन्नो हम 1 सिंदूरम माँ भगवती समर्पयामि। मोहित प्रसाद अमुक गोत्रोत्पन्नो हम 1 सिंदूरम माँ भगवती समर्पयामि। श्वेतलाना आस्था कश्यप गोत्रोत्पन्नो हम 1 सिंदूरम माँ भगवती समर्पयामि। निरूपमा दुरई राज श्रवण गोत्रोत्पन्नो हम निरूपमा दुरई राज नामन्य अमुक गोत्रोत्पन्न हम 1 सिंदूरम माँ भगवती समर्पयामि। श्वेता कर्ण दवे गौतम गोत्रोत्पन्न हम 1 सिंदूरम माँ भगवती समर्पयामि। तुषार रश्मि अहिर कश्यप गोत्रोत्पन्न हम 1 सिंदूरम माँ भगवती समर्पयामि। मधु गुप्ता सिंगल गोत्रोत्पन्न हम 1 सिंदूरम माँ भगवती समर्पयामि। प्रणव मुक्ता मुंद्रा पाराशर गोत्रोत्पन्न हम 1 सिंदूरम माँ भगवती समर्पयामि। फ्रांसिस विक्टोरिया कश्यप गोत्रोत्पन्न हम 1 सिंदूरम माँ भगवती समर्पयामि। सर्वे यजमानानां माँ भगवती कृपा प्राप्ति कामनार्थ 1 सिंदूरम समर्पयामि। तस्य लड्डू प्रसादम। श्री संजीव कट्टरमल कश्यप गोत्रोत्पन्न हूँ माँ भगवती लड्डू प्रसाद 250 ग्राम राजराजेश्वरी त्रिपुर सुंदरी माँ भगवती समर्पयामि। स्वगता विश्वास आलिम मन गोत्रोत्पन्नो हम 100 ग्राम लड्डू प्रसाद माँ भगवती समर्पयामि। राघव शर्मा मेहरा सानंद ब्राह्मण गोत्रोत्पन्नो हम 100 ग्राम लड्डू प्रसाद माँ भगवती समर्पयामि। राजीव सक्सेना कश्यप गोत्रोत्पन्नो हम 100 ग्राम लड्डू प्रसाद माँ भगवती समर्पयामि। हमारे रखो गिराए दे सब। नीरज दांगी नामन्यः अमुक गोत्रोत्पन्नो हम 100 ग्राम लड्डू प्रसाद माँ भगवती समर्पयामि। अनुराग अग्रवाल नामन्यः मित्तल गोत्रोत्पन्नो हम 100 ग्राम लड्डू प्रसाद माँ भगवती समर्पयामि। टाटा वेंकट कल्याण राम कौंडिन्यस्य गोत्रोत्पन्नो हम 100 ग्राम लड्डू प्रसाद माँ भगवती समर्पयामि। नीलांजन सह अलीमन नामन्यः नीलांजन सह नामन्यः अलीमन गोत्रोत्पन्नो हम 100 ग्राम लड्डू प्रसाद माँ भगवती समर्पयामि। देवव्यांश धर्मेंद्र कुमार जैन नामन्या चौराडिया गोत्रोत्पन्नो हम 100 ग्राम लड्डू प्रसाद माँ भगवती समर्पयामि। श्वेतलाना आस्था नामन्य यजमानस कश्यप गोत्रोत्पन्नो 100 ग्राम लड्डू प्रसाद माँ भगवती समर्पयामि। वसंत श्रीवास वशिष्ठ गोत्रोत्पन्नो 100 ग्राम लड्डू प्रसाद माँ भगवती समर्पयामि। मधु गुप्ता सिंगल गोत्रोत्पन्नो 100 ग्राम लड्डू प्रसाद माँ भगवती समर्पयामि। तस्य चुन्नी अर्पणम। राजीव सक्सेना नामन्यः कश्यप गोत्रोत्पन्नो हम एक चुन्नी माँ भगवती समर्पयामि। श्री संजीव कट्टरमल कश्यप गोत्रोत्पन्नो हम एक चुन्नी माँ भगवती समर्पयामि। किरण नायक शिव गोत्रोत्पन्नो हम एक चुन्नी माँ भगवती समर्पयामि। नीलांजन सह अलीमन नामन्यः नीलांजन सह अलीमन गोत्रोत्पन्नो हम एक चुन्नी माँ भगवती समर्पयामि। राज राज। श्वेतलानास्थानामन्य यजमानस्य कश्यप गोत्रोत्पन्नो हम एक चुन्नी माँ भगवती समर्पयामि। मधुगुप्ता सिंगल गोत्रोत्पन्नाहम एक चुन्नी माँ भगवती समर्पयामि। पथिक दत्त नामन्यः शांडिल्य गोत्रोत्पन्नो हम एक नारियल फलम माँ भगवती श्री राजराजेश्वरी जगत ष्ठात्री समर्पयामि। गणेशा एस.के. राव भरद्वाज गोत्रोत्पन्नो हम एक नारियल फल माँ भगवती समर्पयामि। जेनिया दत्ता मुग्दल्य गोत्रोत्पन्नो हम एक नारियल फल माँ भगवती समर्पयामि। राघव शर्मा मेहरा सानध्य ब्राह्मण गोत्रोत्पन्नो हम एक नारियल फल माँ भगवती समर्पयामि। अभिनंद्रा रेड्डी यज्ञ नारायण नामन्यः एक नारियल फल माँ भगवती समर्पयामि। यतिन मंगेश आचेरकर अमुक गोत्रोत्पन्नो हम एक नारियल फल माँ भगवती समर्पयामि। यतिन राजीव सक्सेना कश्यप गोत्रोत्पन्नो हम एक नारियल फल माँ भगवती समर्पयामि। श्री संजीव कश्यप गोत्रोत्पन्नो हम एक नारियल फल माँ भगवती समर्पयामि। अनुराग अग्रवाल मित्तल गोत्रोत्पन्नो हम माँ भगवती एक नारियल फलम समर्पयामि। किरण नायक नामन्यः शिव गोत्रोत्पन्नो हम एक नारियल फल माँ भगवती समर्पयामि। नीलांजन सह अलीमन गोत्रोत्पन्नो हम एक नारियल फल समर्पयामि। देवयांश धर्मेंद्र कुमार जैन चौरडिया गोत्रोत्पन्नो हम एक नारियल फल माँ भगवती समर्पयामि। श्वेता लाना आस्था नामन्यः यजमानस्य कश्यप गोत्रोत्पन्नो हम एक नारियल फलं माँ भगवती समर्पयामि। मधु गुप्ता सिंगल गोत्रोत्पन्नो हम एक नारियल फलं समर्पयामि। तस्य पुष्पटोकरीयां समर्पयामि। बंदिता मुखर्जी भरद्वाज गोत्रोत्पन्नो हम पुष्पटोकरीयां माँ भगवती समर्पयामि। एक मिनट। वंदिता मुखर्जी भरद्वाज गोत्रोत्पन्नो हम एक टोकरी माँ भगवती पुष्पम समर्पयामि। श्री संजीव कट्टरमल कश्यप गोत्रोत्पन्नो हम एक पुष्प टोकरी माँ भगवती समर्पयामि। नीलांजन सह अलीमन गोत्रोत्पन्नो हम एक पुष्प टोकरी माँ भगवती समर्पयामि। मधु गुप्ता सिंगल गोत्रोत्पन्नो हम एक पुष्प टोकरी माँ भगवती समर्पयामि। कंचना मुरलीधर भरद्वाज गोत्रोत्पन्नो हम एक पुष्प टोकरी माँ भगवती समर्पयामि। गैसा SK Rao Bharadwaj गोत्रोत्पन्नो हम माँ भगवती एक पुष्प टोकरी समर्पयामि। विश्वनामन्यः कश्यप गोत्रोत्पन्नो हम एक टोकरी पुष्प माँ भगवती समर्पयामि। राजीव सक्सेना कश्यप गोत्रोत्पन्नो हम एक टोकरी माँ भगवती पुष्पम समर्पयामि। श्री संजीव कट्टरमल कश्यप गोत्रोत्पन्नो हम माँ भगवती एक पुष्प टोकरी समर्पयामि। अनुराग अग्रवाल मित्तल गोत्रोत्पन्नो हम माँ भगवती एक पुष्प टोकरी माँ समर्पयामि। किरण नायक नामन्य शिव गोत्रोत्पन्नो हम एक पुष्प टोकरी माँ भगवती समर्पयामि। नीलांजन सह अलीमन गोत्रोत्पन्नो हम एक पुष्प टोकरी माँ भगवती समर्पयामि। श्वेतलाना आस्था नामन्य कश्यप गोत्रोत्पन्नो हम एक पुष्प टोकरी माँ भगवती समर्पयामि। मधु गुप्ता सिंगल गोत्रोत्पन्नो हम माँ भगवती एक पुष्प टोकरी समर्पयामि। देवयांश धर्मेंद्र कुमार जैन चौरडिया गोत्रोत्पन्नो हम एक पुष्प टोकरी माँ भगवती समर्पयामि। सनी बुलडोर कश्यप गोत्रोत्पन्नो हम माँ भगवती एक पुष्प टोकरी समर्पयामि। बोलिए राज राजेश्वरी माँ भगवती भैया की जय हो। गणेशा SK Rao Bharadwaj गोत्रोत्पन्नो हम एक लाल धागा माँ भगवती समर्पयामि। सुनील विश्वास कश्यप गोत्रोत्पन्नो हम एक लाल धागा माँ भगवती समर्पयामि। अभिंद्रा रेड्डी नामन्य यज्ञ नारायण गोत्रोत्पन्नो हम एक लाल धागा माँ भगवती समर्पयामि। विश्व नामन्य कश्यप गोत्रोत्पन्नो हम एक लाल धागा माँ भगवती समर्पयामि। राजीव सक्सेना कश्यप गोत्रोत्पन्नो हम एक लाल धागा माँ भगवती समर्पयामि। श्री संजीव कट्टरमल कश्यप गोत्रोत्पन्नो हम एक लाल धागा माँ भगवती समर्पयामि। अनुराग अग्रवाल मित्तल गोत्रोत्पन्नो हम एक लाल धागा माँ भगवती समर्पयामि। नीनार्जन सह अली मन गोत्रोत्पन्नो हम एक लाल धागा माँ भगवती समर्पयामि। मधु गुप्ता सिंगल गोत्रोत्पन्नो हम एक लाल धागा माँ भगवती समर्पयामि। कपिल कुमार कश्यप गोत्रोत्पन्नो हम एक लाल धागा माँ भगवती समर्पयामि। देवयांश धर्मेंद्र कुमार जैन चौरडिया गोत्रोत्पन्नो हम एक लाल धागा माँ भगवती समर्पयामि। श्रृंगार थाली आदित्य कशिवले नामन्यः कश्यप गोत्रोत्पन्नो हम माँ भगवती एक श्रृंगार थाली समर्पयामि। गणेशा SKS Rao Bharadwaj गोत्रोत्पन्नो हम एक श्रृंगार थाली माँ भगवती समर्पयामि। जैनिया दत्ता मुद्गल्य गोत्रोत्पन्नो हम एक श्रृंगार थाली माँ भगवती समर्पयामि। जयंती देवी चौहान चंद्रायन गोत्रोत्पन्नो हम एक श्रृंगार थाली माँ भगवती समर्पयामि। मयूर कुमार लांगलोधा कड़वा ऋषि कश्यप गोत्रोत्पन्नो हम एक श्रृंगार थाली माँ भगवती समर्पयामि। अविंद्रा रेड्डी नामन्यः यज्ञ नारायण गोत्रोत्पन्नो हम एक श्रृंगार थाली माँ भगवती समर्पयामि। विश्वनामन्या कश्यप गोत्रोत्पन्नो हम एक श्रृंगार थाली माँ भगवती समर्पयामि। राजीव सक्सेना कश्यप गोत्रोत्पन्नो हम एक श्रृंगार थाली माँ भगवती समर्पयामि। श्री संजीव कट्टरमल कश्यप गोत्रोत्पन्नो हम एक श्रृंगार थाली माँ भगवती समर्पयामि। अनुराग अग्रवाल नामन्य मित्तल गोत्रोत्पन्नो हम एक श्रृंगार थाली माँ भगवती समर्पयामि। शरद शिखा स्वामी नामन्य यजमान शिव गोत्रोत्पन्नो हम एक श्रृंगार थाली माँ भगवती समर्पयामि। नीलाजन सहा नामन्य हालीमन गोत्रोत्पन्नो हम एक श्रृंगार थाली समर्पयामि। मधु गुप्ता सिंगल गोत्रोत्पन्नो हम एक श्रृंगार थाली माँ भगवती समर्पयामि। तस्य चूड़ी समर्पयामि। विदुषी कश्यप गोत्रोत्पन्नो हम एक चूड़ी माँ भगवती समर्पयामि। एक विदुषी नामन्यः कश्यप गोत्रोत्पन्नो हम एक चूड़ी माँ भगवती समर्पयामि। आशीर्वाद दास नामन्य उदालस्य गोत्रोत्पन्नो हम एक चूड़ी माँ भगवती समर्पयामि। अविनाश नारखेड़े कपिल मुनि नामन्य कपिल मुनि गोत्रोत्पन्नो हम एक चूड़ी माँ भगवती समर्पयामि। अनिक दास कश्यप गोत्रोत्पन्नो हम एक चूड़ी माँ भगवती समर्पयामि। पीस मल्होत्रा कौशल गोत्रोत्पन्नो हम एक चूड़ी माँ भगवती समर्पयामि। हरविंदर सिंह नामन्य रतन कंठ गोत्रोत्पन्नो हमेक चूड़ीमा भगवती समर्पयामि। निधि मल्लिक नामन्यः कश्यप गोत्रोत्पन्नो हमेक चूड़ीमा भगवती समर्पयामि। राजीव सक्सेना कश्यप गोत्रोत्पन्नो हमेक चूड़ीमा भगवती समर्पयामि। श्री संजीव कट्टरमल कश्यप गोत्रोत्पन्नो हमेक चूड़ीमा भगवती समर्पयामि। किरण नायक नामन्यः शिव गोत्रोत्पन्नो हमेक चूड़ीमा भगवती समर्पयामि। नीरांजन सहा लीमन गोत्रोत्पन्नो हमेक चूड़ीमा भगवती समर्पयामि। देव्यांश धर्मेंद्र कुमार जैन चौरडिया गोत्रोत्पन्नो हमेक चूड़ीमा भगवती समर्पयामि। निरूपा दुरैराज नामन्यः अमुक गोत्रोत्पन्नो हमेक चूड़ीमा भगवती समर्पयामि। राधिका जौहर नामन्यः कश्यप गोत्रोत्पन्नो हमेक चूड़ीमा भगवती समर्पयामि। तुषार रश्मि अहिर नामन्यः कश्यप गोत्रोत्पन्नो हमेक चूड़ीमा भगवती समर्पयामि। मधु गुप्ता सिंगल गोत्रोत्पन्नो हमेक चूड़ीमा भगवती समर्पयामि। प्रणव ममता वृंदावन नामन्यः पाराशर गोत्रोत्पन्नो हमेक चूड़ीमा भगवती समर्पयामि। जगत अधिष्ठात्री राजराजेश्वरी मां अम्बा पराम्बा लक्तम्बा माता की जय हो। अभी राज राजेश्वरी जगत अधिष्ठात्री श्री महात्रिपुर सुंदरी ललितांबा एवं माँ भगवती काम कामेश्वरी का स्तुति पूजन अर्चन जो भी चढ़ावा करना था संपन्न हुआ। अब हम सभी श्री महाकालेश्वर जी का अभिषेक रुद्राभिषेक करने के लिए यहाँ से चलेंगे और भगवान शिव जी को सभी लोग मानसिक रूप से वहीं से नैमिषारण्य में बैठे अपने अपने यथास्थान से बैठे बैठे श्री महाकालेश्वर भगवान शिव जी का ध्यान करेंगे। बोलिए राज राजेश्वरी जगत अधिष्ठात्री भगवती पराम्बा जगदम्बा माता की जय हो। सांब सदाशिव महाकालेश्वर देवताभ्यो नमः। ध्याये नित्यं महेशं रजतगिरनिभं चारुचन्द्रावतंसं रत्नाकल्पज्वलाङ्गपरसुमृगवरा भीतिहस्तं प्रसन्नम् पद्मासीनं समन्तात् स्तुतिममरगणै व्याघ्रकृतिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं श्रीसाम्ब सदाशिवायै नमः। प्रकाश प्रथामणि नामन्यः नभिल्ला गोत्रोत्पन्नोऽहं 250 ml दुग्धधारां माँ भगवत दुग्धधारां महाकालेश्वर देवता समर्पयामि। प्रणव कुमार सुबोध शुक्ला नामन्यः कुत्सत् गोत्रोत्पन्नोऽहं 250 ग्राम दूध श्री शाम सदाशिव महाकालेश्वर देवता समर्पयामि। चिराग चंद्र बंजानी अभिमन्यु उपमन्यु गोत्रोत्पन्नोऽहं 250 ग्राम दूध शाम सदाशिव महाकालेश्वर देवता समर्पयामि। वेंकट साई वरप्रसाद वपंगी गौतम गणेश लक्ष्य मार्वल नामन्यः नागेश्वर गोत्रोत्पन्नोऽहं 250 ग्राम दुग्ध धारां शाम सदाशिव समर्पयामि। सुमन घोष नामन्या मधुकुल गोत्रोत्पन्नोऽहं 250 ग्राम दुग्ध धारां शाम सदाशिव समर्पयामि। रतीश रविंद्रनाथन नायर कश्यप गोत्रोत्पन्नोऽहं 250 ग्राम दुग्ध धारां समर्पयामि। कार्तिकेय शुक्ला नामन्यः गोत्रोत्पन्नोऽहं 250 ग्राम दुग्ध धारां समर्पयामि। अनिक दास कश्यप गोत्रोत्पन्नोऽहं 250 ग्राम दुग्ध धारां समर्पयामि। संजीव श्रीवास्तव कश्यप गोत्रोत्पन्नोऽहं 250 ग्राम दुग्धारां श्री साम सदाशिव समर्पयामि। टाटा वेंकट कल्याण नाम कौंडिन्यस्य गोत्रोत्पन्नोऽहं 250 ग्राम दुग्धारां श्री साम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। स्वस्तिका सिंह कश्यप गोत्रोत्पन्नोऽहं श्री साम सदाशिव महाकालेश्वर देवताभ्यो 250 ग्राम दुग्धारां समर्पयामि। रतन साहा अलबयान गोत्रोत्पन्नोऽहं 500 ग्राम दुग्धधारां श्री साम्ब सदाशिव महाकालेश्वर देवताभ्यो नमः समर्पयामि। दही छोड़ेंगे अब, दही छोड़ेंगे। वैभव रंजित कदम नामन्यः कश्यप गोत्रोत्पन्नोऽहं 250 ग्राम चम्मच से छोड़ो, उठा करके हाथ में ले लो कटोरा, ऐसे बैठे रहो, कटोरा हाथ में ले लो, ऐसे उस हाथ में पकड़ो, चम्मच से छोड़ते रहो, धीरे धीरे। वैभव रंजित कदम कश्यप गोत्रोत्पन्न हम 250 ग्राम दधि श्री शाम सदाशिव समर्पयामि। वेंकट साई और प्रसाद वपंगी गौतमी गणेश लक्ष्य मार्वल नामन्यः नागेश्वर गोत्रोत्पन्न हम 250 ग्राम दधि श्री शाम सदाशिव महाकालेश्वर देवता समर्पयामि। सुमन घोष मधुकुल गोत्रोत्पन्न हम 250 ग्राम दधि श्री साम्ब सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। रतीश रविंद्रनाथ नायर कश्यप गोत्रोत्पन्नो हम 250 ग्राम दधि धारां श्री साम्ब सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। रतीश रविंद्रनाथ नायर कश्यप गोत्रोत्पन्नो हम 250 ग्राम दधि श्री साम्ब सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। अनिकदास कश्यप गोत्रोत्पन्नो हम 250 ग्राम दधि श्री साम्ब सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। टाटा वेंकट कल्याण राम कौंडिन्यस्य गोत्रोत्पन्नो हम 250 ग्राम दधि श्री महाकालेश्वर देवताभ्यो साम्ब सदाशिव देवताभ्यो नमः समर्पयामि। रतन साहा अलबयान गोत्रोत्पन्नो हम 500 ग्राम दही श्री साम्ब सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। तस्य श्री विष्णु प्रशांत शिवा, चम्मच ले लो। श्री बी विष्णु प्रशांत शिवा गोत्रोत्पन्नो हम 10 ग्राम शहद श्री साम्ब सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। धीरे धीरे। मुरलीधरन ऋषभ राशि मिरुगा शीर्षम मुरलीधरन ऋषाभम ऋषाभा राशि मिरुगा शीर्षम शिवा गोत्रोत्पन्नोहम 10 ग्राम शहद श्री शाम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। वैभव रंजित कदम कश्यप गोत्रोत्पन्नोहम 10 ग्राम शहद श्री शाम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। वेंकट साई वर प्रसाद वपंगी गौतमी गणेश लक्षवारवल नागेश्वर गोत्रोत्पन्नोहम 10 ग्राम शहद श्री शाम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। प्रकाश प्रथापनी नभिल्ला गोत्रोत्पन्नोहम 10 ग्राम शहद श्री शाम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। रतीश रविंद्रनाथन नायर कश्यप गोत्रोत्पन्नोहम 10 ग्राम शहद श्री शाम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। सुमन मंडल सांडिल्य गोत्रोत्पन्नोहम 10 ग्राम सहित श्री साम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। अनिका दास कश्यप गोत्रोत्पन्नोहम 10 ग्राम सहित साम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। पीयूष मल्होत्रा कौशल गोत्रोत्पन्नोहम 10 ग्राम सहित श्री साम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। टाटा वेंकट कल्याण नाम कौंडिन्य गोत्रोत्पन्नोहम 10 ग्राम सहित श्री राम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। पिंकी सिद्धिदाता पांडे ब्राह्मण गोत्रोत्पन्नोहम 10 ग्राम सहित श्री राम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। महेश जाहवली भरद्वाज गोत्रोत्पन्नोहम 10 ग्राम सहित श्री राम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। हर्षराज कश्यप गोत्रोत्पन्नोहम श्री राम सदाशिव महाकालेश्वर देवताभ्यो नमः 10 ग्राम सहित समर्पयामि। रतन साहा अलबायान गोत्रोत्पन्नोहम 50 ग्राम सहित श्री राम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। श्री साम्ब सदाशिवाय नमः। सर्वै यजमानानां शहदं समर्पयामि। तस्य धरतूर फलम समर्पयामि। रख दो चम्मच हटा दो। ओम विदुषी नामन्यः कश्यप गोत्रोत्पन्नोहम श्री साम्ब सदाशिव महाकालेश्वर देवताभ्यो नमः एक धर्तूल फलम समर्पयामि। पथिक दत्त सांडिल्य गोत्रोत्पन्नोहम एक धर्तूल फलम समर्पयामि। वैभव रंजित कदम कश्यप गोत्रोत्पन्नोहम एक धर्तूल फलम समर्पयामि। पथिक दत्त सांडिल्य गोत्रोत्पन्नोहम एक धर्तूर फलम साम्ब सदाशिव महाकालेश्वर देवता समर्पयामि। वैभव रंजित कदम कश्यप गोत्रोत्पन्नोहम एक धर्तूर फलम साम्ब सदाशिव समर्पयामि। काजल अरविंद कुमार ठक्कर कश्यप गोत्रोत्पन्नोहम एक धर्तूर फलम समर्पयामि। वीणा विनोद कात्यायनी मनहर्ष गोत्रोत्पन्नोहम एक धर्तूर फलम समर्पयामि। वेंकट साई वरप्रसाद बंगी गौतमी गणेश लक्ष्य मार्बल नागेश्वर 11 बिल्वपत्री समर्पयामि। रतन साहा अलबयान गोत्रोत्पन्नोहम 11 बिल्वपत्री साम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। सुमन घोष मधुकुल गोत्रोत्पन्नोहम 11 बिल्वपत्र श्री साम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। प्रवीण नामन्य हरिंदा गोत्रोत्पन्नोहम 11 बिल्वपत्र साम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। रतीश रविंद्रनाथन नायर कश्यप गोत्रोत्पन्नोहम 11 बिल्वपत्र साम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। टाटा वेंकट कल्याण नाम कौंडिन्य गोत्रोत्पन्नोहम 11 बिल्वपत्री साम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। अनमोल कुमार उमाशंकर रोय वत्स गोत्रोत्पन्नोहम 21 बिल्वपत्री श्री साम सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। तस्य चूड़ी समर्पयामि। पूजा MA अलिमान्य गोत्रोत्पन्नोहम 1 चूड़ी भगवती गौरी देव्यै समर्पयामि। पीछे उसे घूम जाओ। भास्वती देव नामन्या कश्यप गोत्रोत्पन्नोहम 1 चूड़ी माँ भगवती गौरी दिव्य समर्पयामि। वेंकट साई वरप्रसाद वपंगी गौतमी गणेश लक्ष्य मार्बल नागेश्वर गोत्रोत्पन्नोहम 1 चूड़ी माँ भगवती गौरी दिव्य समर्पयामि। नीलांजन शाह अलेमान गोत्रोत्पन्नोहम 1 चूड़ी भगवती श्री गौरी दिव्य नमः समर्पयामि। रतन शाह अलबायान गोत्रोत्पन्नोहम 1 चूड़ी माँ भगवती गौरी दिव्य समर्पयामि। हर्षिता पटनायक भरद्वाज गोत्रोत्पन्नोहम माँ भगवती 1 चूड़ी समर्पयामि। 1 चूड़ी चढ़ाओ। हर्षिता पटनायक भरद्वाज गोत्रोत्पन्नम 1 चूड़ी माँ भगवती समर्पयामि। तस्य माँ भगवत्यै नमः। रुद्राक्षं साम्ब सदाशिव वेंकट साई वरप्रसाद वपंगी गौतमी गणेश लक्ष्य मार्बल 1 नागेश्वर गोत्रोत्पन्नोहम 1 रुद्राक्ष फलम 1 रुद्राक्ष फलम समर्पयामि। रतन साहा अलबयान गोत्रोत्पन्नोहम 1 रुद्राक्ष फलम साम्ब सदाशिव समर्पयामि। रतीश रविंद्रनाथन नायर कश्यप गोत्रोत्पन्नहम 1 रुद्राक्ष साम्ब सदाशिव समर्पयामि। टाटा वेंकट कल्याणाम कौंडिन्य गोत्रोत्पन्नम 1 रुद्राक्ष साम्ब सदाशिव महाकालेश्वर देवता समर्पयामि। वेंकट साई वरप्रसाद वपंगी गौतमी गणेश लक्ष्य मार्बल नागेश्वर गोत्रोत्पन्नोहम 1 रुद्राक्ष साम्ब सदाशिव देवताः समर्पयामि। रतन साहा अलबयान गोत्रोत्पन्नोहम 1 रुद्राक्ष श्री साम्ब सदाशिव महाकालेश्वर देवताभ्यो समर्पयामि। रतीश रविंद्रनाथन नायर कश्यप गोत्रोत्पन्नोहम 1 रुद्राक्ष फलम समर्पयामि। श्याम सुंदर शर्मा नामन्यः गौतम गोत्रोत्पन्नोहम 5 धर्तूर फलम श्री 5 धर्तूर फलम समर्पयामि। ओम प्रकाश शर्मा गौतम गोत्रोत्पन्नोहम 5 धर्तूर फलम शाम्ब सदाशिव देवता समर्पयामि। कुमकुम माँ भगवती वेंकट साई वरप्रसाद वपंगी गौतमी गणेश लक्ष्य मार्बल नामन्यः नागेश्वर गोत्रोत्पन्नोहम 1 कुमकुम माँ भगवती गौरी देव्यै समर्पयामि। नीलांजन साह आलेमन गोत्रोत्पन्नोहम, नीलांजन साह अलेमान गोत्रोत्पन्नोहम, एक कुमकुम डिब्बी मां भगवती समर्पयामि। रतीश रविंद्रनाथन नायर कश्यप गोत्रोत्पन्नोहम, एक सिंदूर डिब्बी मां भगवती समर्पयामि। निरंजन राया कौशिक गोत्रोत्पन्नोहम, एक सिंदूर डिब्बी मां भगवती समर्पयामि। फूल टोकरी। रतन साह अलबयान गोत्रोत्पन्नोहम, एक फूल टोकरी मां भगवती गौरी दिव्य समर्पयामि। सुमन मंडल नामन्यः सांडिल्य गोत्रोत्पन्नोहम, एक पुष्प टोकरी मां भगवती शिव जी के पास रखो। माँ श्री श्याम सदाशिव महाकालेश्वर देवता फूल पुष्प टोकरी समर्पयामि। रख दो। श्रृंगार पेटिकाम वेंकट साई वर प्रसाद वपंगी गौतमी गणेश लक्ष्य मार्बल नामन्य नागेश्वर गोत्रोत्पन्नोहम, एक श्रृंगार थाली मां भगवती गौरी देव्यै समर्पयामि। नीलांजन सा अलेमान गोत्रोत्पन्नोहम, एक श्रृंगार थाली मां भगवती गौरी देव्यै समर्पयामि। प्रवीण रिंदा गोत्रोत्पन्नोहम, एक श्रृंगार थाली मां भगवती गौरी देव्यै समर्पयामि। उदयन सिंह नामन्यः कश्यप गोत्रोत्पन्नोहम, एक श्रृंगार थाली मां भगवती गौरी देव्यै समर्पयामि। टाटा वेंकट कल्याण राम कौंडिन्यस्य गोत्रोत्पन्नोहम, एक श्रृंगार थाली मां भगवती गौरी दिव्य समर्पयामि। नेहा अभिजित नामन्यः भरद्वाज गोत्रोत्पन्नोहम, एक श्रृंगार थाली मां भगवती गौरी दिव्य समर्पयामि। गंगा व बिक्कन्नावर शिवा गोत्रोत्पन्नोहम, एक श्रृंगार थाली मां भगवती गौरी दिव्य समर्पयामि। गंगौर्यै नमः। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। गंगौर्यै नमः, गौरी दिव्य नमः। बोलिए गौरी दिव्य नमः। बोलिए गौरी मैया की जय। राज राजेश्वरी महात्रिपुर सुंदरी जगत अधिष्ठात्री माँ भगवती श्री ललितांबा माता की जय हो। काम कामेश्वरी माँ भगवती आदिशक्ति भगवती पराम्बा जगदम्बा माता की जय हो। शाम्ब सदाशिव महाकालेश्वर देवता संपूर्ण परिवारस्य सर्वे यजमानानां कल्याण हितवे बोले महाकालेश्वर भगवान शंकर की जय हो। सभी प्यारे भक्तों, अब महाकालेश्वर शाम्ब सदाशिव का अभिषेक संपन्न हुआ। इसके बाद हम सभी आपके कल्याण के लिए भगवान शिव जी से प्रार्थना करते हुए, राज राजेश्वरी की अभीष्ट प्रार्थना करते हुए यज्ञ कुंड पे चलेंगे, जिसके द्वारा सीधे माँ भगवती राज राजेश्वरी ललितांबा काम कामेश्वरी एवं श्री महाकालेश्वर देवता को हव्य प्राप्त होगी, वो हमें बहुत ही कृपा प्राप्त होगी। बोलिए राज राजेश्वरी मैया की जय हो। बसवो देवता रुद्रो देवता मरुतो देवता सबुर्भावहि यज्ञपुरुष देवताभ्यो नमः। बोली यज्ञपुरुष भगवान की जय हो। राजराजेश्वरी जगत अधिष्ठात्री महामाई आदिशक्ति श्री ललिता महात्रिपुर सुंदरी माता की जय जय हो। हो। ॐ भू स्वाहा इदं भो इदं न मम। ॐ अग्नै स्वाहा इदम् अग्नै इदं न मम। ॐ भुवा स्वाहा इदं भुवा इदं न मम। ॐ प्रजापत्यै स्वाहा इदं प्रजापत्यै न मम। ॐ इन्द्राय स्वाहा इदमिन्द्राय इदं न मम। धामाणप्रहारं तस्य ॐ श्रीगङ्गणपतये नमः स्वाहा। ॐ सूर्याय नमः स्वाहा। ॐ चन्द्राय नमः स्वाहा। ॐ भौमाय नमः स्वाहा। ॐ बुधाय नमः स्वाहा। ॐ गुरवे नमः स्वाहा। ॐ शुक्राय नमः स्वाहा। ॐ शनिश्चराय नमः स्वाहा। ॐ राहवे नमः स्वाहा। ॐ केतवे नमः स्वाहा। सर्वरिष्ट सूर्यादि नवग्रह देवताभ्यो नमः स्वाहा। ॐ ऐं ह्रीं क्लीं चामुण्डा विच्चै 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 स्वाहा। ॐ श्रीं श्रेय नमः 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 स्वाहा। ॐ क्रीं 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 कालिकादिभ्यै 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 नमः स्वाहा। ॐ ऐं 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 नमः स्वाहा। ॐ हं हनुमतये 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 नमः स्वाहा। ॐ श्रीं श्रेय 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 नमः स्वाहा। ॐ भ्रं भ्रं क्रीं क्रीं कालभैरवाय हुं फट् स्वाहा। ॐ भ्रं भ्रं क्रीं क्रीं कालभैरवाय हुं फट् स्वाहा। ॐ भ्रं भ्रं क्रीं क्रीं कालभैरवाय हुं फट् स्वाहा। ॐ भ्रं भ्रं क्रीं क्रीं कालभैरवाय हुं फट् स्वाहा। ॐ भ्रं भ्रं क्रीं क्रीं कालभैरवाय हुं फट् स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम भ्रम भ्रम क्रीं क्रीं काल भैरवाय हुं फट स्वाहा। ओम नमः शंकराय नमः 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 स्वाहा। देवी प्रपन्नार्तति हरे प्रसीद प्रसीद मातर जगतौखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वरितमेश्वरी देव चराचरस्य स्वाहा। सर्वाबाधाविनिर्मुक्तो धनधान्य सुधान्विता मनुष्यो मतप्रसादेन भविष्यति न संशया स्वाहा। सर्वाबाधाविनिर्मुक्तो धनधान्य सुधान्वितः मनुष्यो मतप्रसादेन भविष्यति न संशया स्वाहा। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते स्वाहा। सर्वाबाधाविनिर्मुक्तो धनधान्य मनुष्यो मतप्रसादेन भविष्यति न संशया स्वाहा। रोगान शेषान् यपहन्ति दुष्टा रुष्टा तु कामान सकलान् अभीष्टान् त्वामाश्रितानां विपन्नराणां त्वामाश्रितं आश्रय प्रियन्ते स्वाहा। सर्वाबाधाविनिर्मुक्तो धनधान्यसुतान्विता मनुष्यो मतप्रसादेन भविष्यति न संशया स्वाहा। दारिद्र्य दुःख भयहारिणी तदन्या सर्वोपकारकरणाय सदारचित्त स्वाहा। दारिद्र्य दुःख भयहारिणी तदन्या सर्वोपकारकरणाय सदारचित्त स्वाहा। दुर्गे स्मृता हर्षभीतिमशेषजन्तौ स्वस्तिदामत्वतीव शुभां ददासि स्वाहा। दुर्गे स्मृता हर्षभीतिमशेषजन्तौ स्वस्ति स्मृतामत्वतीव शुभां ददासि। दारिद्र्य दुःख भयहारिणी तदन्या सर्वोपकारकरणाय सदारचित्त स्वाहा। सर्वाबाधाविनिर्मुक्तो धनधान्यसुतान्विता मनुष्यो मतप्रसादेन भविष्यति न संशया स्वाहा। ओम सर्वेभ्यो देवेभ्यो नमः स्वाहा। ओम सर्वतो भद्रमंडल देवताभ्यो नमः स्वाहा। ओम षोडशमातृके नमः स्वाहा। ओम सप्तघृतमातृके नमः स्वाहा। ओम क्षेत्रपाल देवताभ्यो नमः स्वाहा। ओम मंदिर प्रांगणावाहि सर्वदेवी देवताभ्यो नमः स्वाहा। राज राजेश्वरी जगदीष्टात्री भगवती श्री ललितांबा देव्यै नमः स्वाहा। काम कामेश्वरी देव्यै नमः स्वाहा। महाकालेश्वर देवताभ्यो नमः स्वाहा। ओम सर्वेभ्यो देवेभ्यो नमः स्वाहा। सर्वेभ्यो देवेभ्यो नमः स्वाहा। सर्वेभ्यो देवेभ्यो नमः स्वाहा। सर्वेभ्यो देवेभ्यो नमः स्वाहा। बोल यज्ञ पुरुष भगवान की जय हो। यथोचित सामग्र्यात हस्तोक्तत पुष्पाणि हरिः ओम। यज्ञेन यज्ञमहिजन्त देवस्तानि धर्माणि प्रथमान्यासन्नाते हनाकं महिमाना सन्ति देवाः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय सर्वमेवावशिष्यते। सर्वेभ्यो देवेभ्यो नमः। पूर्णाहुते नमः स्वाहा। बोल यज्ञ पुरुष भगवान की जय हो। ओम अग्निर्देवता वातो देवता सूर्यो देवता वसवो देवता। रुद्रो देवता मरुतो देवता। बोले श्री महाकाली भगवती आदिशक्ति राजराजेश्वरी जगदिष्ठात्री पराम्बा जगदम्बा माता की जय। जय हो। काम कामेश्वरी भगवती माता की जय। महाकालेश्वर भगवान शंकर की जय हो। बंद।